हरि ओम सहस्रशीर्षा पुरुषा सहस्राक्ष सहस्रपात स भूमिगुं सर्वतः स्मृतवात्यतिष्ठदशाङ्गुलं पुरुषै वेदगुं सर्वं जभूतं च भाव्यम् उतामृतत्वशेषानो जदन्येनातिरोहति एतावानस्य जायाश्च पूरुकः पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पूरुकः पादसेहा भवत् पुनः ततो भगवं व्यक्रमत्सनसने अभि ततो विराड जायत विराजो आदिपूरुकः स जातो अत्यरिच तत्पश्चात् भूमिमतो पुरः तस्माद्यज्ञात् सर्वभूतः सम्भृतं प्रकदाज्यं पशुस्ताश्चक्रे वायव्य नारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूतारिचा सामान्य जगिरि दाग्वंसी जगिरे तस्माद्यजु तस्मादजायत तस्मादस्वा अजायन्त जेके च भयादता गावो जगिरे तस्माज्जाता अजावयः बरहेके प्राक्षन् परकञ्जातमग्रतः तेन देवायजन्त साध्यारिखयश्च जैज्जत्परखं व्यददो कतिधावकल्पयन्न मोकं किमस्यासीत् किं बाहु किमुरुपादा उचेते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदस्य जतवैस्यः पदव्यागुं शूद्रो अजायत चन्द्रमा मनस जातश्चक्षुः सूर्य अजायत द्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषाद्यौषमवर्तत पदव्यां भूमृदिशः श्रोत्रार्थता लोकान् अगलपयन्न जत्परखेण हविखाधीमा जज्ञमतन्वत राज्यं ग्रीग्म इदमः शरद्धविः सप्तास्याशन् परिदयस्त्रीः सप्त समिदाः कृताः देवा जदज्ञं तन्वाना अवदनन् परकं पशम् जग्नेराजज्ञामायजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकां महिमानः सचन्त जत्र पूर्वे साद्याः शान्ति देवाः अदिव्याः संवृतः पृथ्वीरसाश्च विश्वकर्मणः तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्नि वेदाहमेतां परकं महान्तमादित्यवर्णं तमसा परसतात् त्वमेव वेदित्वाति मे मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमान बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रभुवनानि विश्वा देव्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्य जातो नम रुचाय ब्राह्मय रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्यातस्य देवा आसन्वसि श्रेष्यते लक्ष्मी सप्तम्यां बहुरात्रि
पार्श्वे नक्षत्राणि रूपमस्मिन् व्यातं ईश्वरन्निषाणां मयिकाणां सर्वलोकमयिकाणां हरिः ॐ